आसत्येन रजसा वर्तमानो निवेशयन्नमृतन्मर्त्यं च हिरण्य एन सविता रथेन देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसं अस्य यज्ञस्य सुकृतं येषामीषे पशुपतिः पशूनां चतुष्पदमुतजद्विपदां निष्क्रीतोऽयं यज्ञियं भागमेतुरायस्पोषा यजमानस्य सन्तु ॐ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः ॐ शृण्वन्ति श्रोणमृतस्य गोपां पुण्यामस्य उपशृणोमि वाचं महीं देवीं विष्णुपत्नीमजोर्यां प्रतीचि मे नागं हविषा यजामः त्रेधा विष्णुरुर्गायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तश्रोणैति श्रव इच्छमानाय पुण्यकृष्णो कैयजमानाय कृण्वतीं श्रवणनक्षत्रदेवता विष्णवे नमः ॐ आनो भद्राक्रतवो यन्तु विश्वताः।